श्री शनिदेवाय नमः। श्री शनि अष्टोत्तर शतनाम स्तोत्रम। ध्यानम नीलांजन समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड संभूतम तम नमामि शनैश्चरम्। स्तोत्र नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छाया सुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युताम्। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शितिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षा स्थूलरोमावलीमुखः। दीर्घो निर्मांगसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घस्यमसुर्जटाधरः। मंदो मंदगतिः खञ्जस्तप्तः संवर्तको यमः गृहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा। कुशी मरुत्कुबेरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यः राज्यदायका। छाया सुतः श्यामलांगो धनहर्ता धनप्रदः क्रूर कर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रुक्षदयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छवी। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां शौर्यच्छाया सुतस्य या पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्।
कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरे विधाय लोह प्रतिमां नरो दुःखाद्विमुच्यते बाधा चान्यगृहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धौ मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमाज्जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो अभूक्षणश्चरः दात्वा राज्ञै वरं कामं शनिश्चान्तर्दधे तदा इति श्री भविष्य महापुराणे नारद प्रोक्तं शनैश्चर स्तव राजनाम श्री सन्न्यष्टोत्तर शतनाम स्तोत्रं संपूर्णम्।